अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कवित्ववाराक्षिनिशागराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नताययो श्रीपतितां समीय कदाचिदप्यशूदरीन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः नमो नमः श्रीगुरुपादुकाभ्यां कालिमूलीगजरात्मकान्ति सरिविराजशकन्यकाभ्यां रूपान्वदाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्याम् आपान्धकारार्कपरं पराभ्यां तापात्र्यहीन्द्रखगेश्वराभ्यां जाड्याभिसंशोषणवादवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां समानिषत्कप्रभवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रिस्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वार्चापराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्ता च भावा प्रणपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगहृदाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिकाभ्यां वैराग्यसाम्राजः पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् हरित्ववाराश्रीनिशागराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां तथाययो श्रीपतितां समीय कदाचिदप्यशूदरीन्द्रवर्य मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कनिकाशपदाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमः नमो नमः श्रीगुरुपादुकाभ्यां कालिमूलीरजरत्नकान्ति सरिविराजशकन्यकाभ्यां
रूपान् वदाम्यं नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां तापान्धकारार्कपरं पराभ्यां तापात्र्याहीन्द्रखगेश्वराभ्यां धार्याभिसंशोषणवादवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमानिषट्कप्रदवैभवाभ्यां समानिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रिस्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्पर्शपराणामखिलेष्टकाभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्तः च भावा प्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां मानिसर्पा व्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां मृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां अनन्तसंसारसमुद्रतार नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसम्प्राजनपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां विद्ववाराशिनिशाकराभ्यां दौर्भाग्यदावाङ्गुलमालिकाभ्यां दूरीकृतानां रविपातिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नाययो श्रीपतितां समीयो कदाचिदभ्यासो हरेन्द्रवर्य मूकाश्च वाचस्पतिकां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कनीकाशपदाकृताभ्यां नानाविमोहानिनिवारिकाभ्यां नमाञ्जनाभीष्टप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां हालिमौलिरजरकान्ति सरिद्विराजनशकन्यकाभ्यां रूपान् वदाभ्यां नतलोकपन्तेः नमो नमः श्रीगुरुपादुकाभ्यां तापान्धकारार्कपरं पराभ्यां तापात्र्याहीन्द्रखगेश्वराभ्यां धार्यातिसंशोषणवादवाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां शमानिषट्कप्रदवैभवाभ्यां समानिदानव्रतदीक्षिताभ्यां रमानवाङ्घ्रिस्थिरभक्तिकाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां साक्षात्पराणामखिलेष्टताभ्यां स्वाहा सहायाक्षदुरन्धराभ्यां स्वान्ता च भावा प्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधि प्रदाभ्यां बोधप्रदाभ्यां कृतमोक्षताभ्यां नमो नमः श्रीगुरुपादुकाभ्यां नमो नमः
नमः श्रीगुरुपादुकाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्